पुरस्तात् केशवपादु चक्रीजाम्बूनदप्रभा पश्चात् नारायणशङ्घी नीलजीमूतसन्निभ इन्दीवरदळश्यामो माधवोर्ध्वं गदाधर गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभ आत्नेयामरविन्दा भो मुसलीमधुसूदनत्रिविक्रमखड्गपाणिर्निवृत्यां ज्वलनप्रभा वायव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभ श्रीधरपट्टसायुध विद्युत्प्रभो हृषी ह्यवाच्यां दिशिमुद्गरी हृत्पद्मे पद्मना भूमे सहस्रार्कसमप्रभं सर्वायुध सर्वशक्ति सर्वज्ञ सर्वतो सर्वतोमुख इन्द्रगोपकसङ्गाशपाशहस्तोपराजित स बाह्याभ्यन्तरं देहम् व्याप्यदामोदरस्थिता एवं सर्वत्रमच्छिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् नास्ति कदाचन ॐ नम इति पुरस्तात् केशवपादु चक्रीजाम्बूनदप्रभ पश्चात् नारायणशङ्घी नीलजीमूदसन्निभ इन्दीवरदळश्यामो माधवोऽर्ध्वं गदाधर गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभ आत्मेयामरविन्दा भो मुसलीमधुसूदनत्रिविक्रमखड्गपाणिर्निवृत्यां ज्वलनप्रभा वायव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभ श्रीधरपट्टसायुध विद्युत्प्रभो हृषी ह्यवाच्यां दिशिमुद्गरी कृत्पत्मे पद्मना भूमे सहस्रार्कसमप्रभं सर्वायुध सर्वशक्ति सर्वज्ञ सर्वतोमुख इन्द्रगोपकसङ्गाशपाशहस्तोपराजित स बाह्याभ्यन्तरं देहम् व्याप्यदामोदरस्थिता एवं सर्वत्रमच्छिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् नास्ति कदाचन ॐ नम इति पुरस्तात् केशवपादु चक्रीजाम्बूनदप्रभा पश्चात् नारायणशङ्घी नीलजीमूतसन्निभ इन्दीवरदळश्यामो माधवोर्ध्वं गदाधर गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभ मुसली मधुसूदन मुसलीमधुसूदनत्रिविक्रमखड्गपाणिर्निवृत्यां ज्वलनप्रभा वायव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभ श्रीधरपट्टसायुध विद्युत्प्रभो हृषी ह्यवाच्यां दिशिमुद्गरी कृत्पद्मे पद्मना भूमे सहस्रार्कसमप्रभं सर्वायुध सर्वशक्ति सर्वज्ञ सर्वतोमुख इन्द्रगोपगसङ्गाशपाशहस्तोपराजित स बाह्याभ्यन्तरं देहम् व्याप्यदामोदरस्थिता एवं सर्वत्रमच्छिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् नास्ति कदाचन ॐ नम इति